శ్రీ విఖనస మహాగురవే నమ శ్రీ సీతారామాభ్యమ ఇరవై రెండవ సర్గా రావణుడు సీతకు రెండు మాసములు గడువు నొసగుట సీతాదేవి నిరాకరింపగా అతడు ఆమెను భయపెట్టి రాక్షస స్త్రీల రక్షణ యందు ఉంచి తన స్త్రీలతో కూడి రాజభవనమునకు తరలిపోవుట సీతాయా వచనం శృత్వా పరుషం రాక్షసాధిప प्रत्युवाच ततस्यीतां विप्रियं प्रियदर्शनां यधा यधा सां त्वयिता वस्य स्त्रीणां तथा तथा यथा यथा प्रियं वक्त्रा परिभूतस्तथा तथा सन्नियच्छति मे क्रोधं त्वयि कामः समुत्थितः द्रवतो हया हयानिवसुसारधिः वामः काममनुष्याणां यस्मिन् किल निबध्यते जने तस्मिंस्तक्रोशः स्नेहश्च किल जायते तस्मात् कारणान्न त्वां घातयामि वरानने वधार्हामवमानार्हाम् मिथ्या प्रव्रजितेरतां परुषानीह वाक्यानि यानि यानि ब्रवीषि मां तेषु तेषु वधो युक्तः तव मैथिलिदारुणः एवमुक्त्वा तु वैदेहीं रावणो राक्षसाधिपः क्रोधसंरम्भसंयुक्तः सीतामुत्तरमब्रवीत् द्वौ मासौ रक्षितव्यौ मे योऽवधिस्ते मया कृतः ममत्वं मम त्वं वरवर्णिनि ऊर्ध्वं द्वाभ्यां तु मासाभ्यां भर्तारं मामनिच्छतीं मम त्वां प्रातरासार्धम् आरभन्ते महानसे तां तर्ज्यमानां सम्प्रेक्ष्य न जानकीं देवगन्धर्वकन्यास्था विषे दुर्विकृते क्षणाः वोष्ठप्रकारैरपरा वक्त्रनेत्रैस्तथापराः सीतामाश्वासयामासुः तर्जितां तेन रक्षसा ताभिराश्वासिता सीता रावणं राक्षसाधिपम् उवाचात्महितं वाक्यं वृत्तः नूनं न ते जनः कश्चित् अस्ति निःश्रेयसे स्थितः निवारयति यो न त्वां कर्मणो स्माद्विगर्हितात् मां हि धर्मात्मनः पत्नीं शचीमिव शचीपतेः त्वदन्यस्त्रिषु लोकेषु प्रार्थयेन्मनसापिकः राक्षसाधमरामस्य ममिततेजसः उक्तवानसि यत्पापं क्व गतस्तस्य मोक्ष्यसे यथा द्रुक् तश्च मातङ्गः शशश्च सहितो वने तदाद्विरदवद्रामः त्वं नीच शशवत्स्मृतः सत्त्वमिक्ष्वाकुनाथं वै क्षिपन्निहसलज्झसे चक्षुषोर्विषयं तस्य न तावदुपगच्छसि इमे ते नयने क्रूरे विरूपे कृष्णपिङ्गले क्षितौ न पतिते कस्मात् मामनार्यनिरीक्षतः तस्य धर्मात्मनः पत्नीं स्नुषां दशरथस्य च कथं व्याहरतो मां ते न जिह्वा पापशीर्यते रामस्य तपनश्चानुपालनात् न त्वां कुर्मि दशग्रीव भस्म तेजसा नापहर्तुमहं शक्य त्वया रामस्य धीमतः विधिस्तवधार्धाय विहितो नात्र संशयः सूरेण दनधभ्रात्रा बलैः समुदितेन च अपोह्य रामं कस्माद्धि दारचौर्य त्वया कृतं सीताया वचनं श्रुत्वा रावणो राक्षसाधिपः विवृत्य नयने क्रूरे जानकीमन्ववैक्षत नीलजीमूतसङ्काशो महाभुजशिरोधरः सत्वगति सिंहसत्त्वगतिश्रीमान् दीप्तजिह्वाग्रलोचनः चलाग्रमकुटप्रांशुः चित्रमाल्यानुलेपनः रक्तमाल्याम्बरधरः तप्ताङ्गदविभूषणः श्रोणीसूत्रेण महता मेचकेन सुसंवृतः अमृतोत्पादनद्धेन भुजङ्गेनेव मन्दरः

इवमूर्तिमान् श्मशान चैत्यप्रतिमो भूषितो अपि भयङ्करः अवेक्षमाणो वैदेहीं कोपसंरक्तलोचनः उवाच रावनः भुजंग भुजङ्ग इव निःस्वसन् अनयेनाभिसम्पन्नम् अर्धहीन मनुव्रते नाशयाम्यह त्वां सूर्यः सन्ध्यामि वौजसा इत्युक्त्वा मैथिलीं राजा रावणशत्रुरावणः सन्धिदेशततः सर्वा राक्षसीर्घोरदर्शनाः एकाक्षीमेककर्णां च कर्णप्रावरणां करना तथा गोकर्णीं हस्तिकर्णीं च लम्बकर्णिं मकर्णिकां हस्तिपाद्यस्वपाद्यौ च गोपादीं पादचूलिकाम् एकाक्षीमेकपादीं च पृथुपादीमपादिकाम् अतिशिरोग्रीवाम अतिकुचोदरी अतिश्य दीर्घजिह्वाम अनाशिका सिंह मुखीं गोमुखी सूकमुखी यथा मद्वसगासीता क्षिप्रं भवति जानकी तथा राक्षस्यः सर्वां क्षिप्रं समेत्य च प्रतिलोमानुलोमैश्च सामदानादिभेदनैः आवर्जयति वैदेहीं दण्डस्योद्यमनेन च इति प्रतिसमादिश्य राक्षसेन्द्र पुनः पुनः काममन्युपरीतात्मा जानकीं पर्यतर्जयत् उपगम्य ततः क्षिप्रं राक्षसी धान्यमालिनी परिष्वज्यदशग्रीवमिदं वचनमब्रवीत् मया क्रीड महाराज सीतया किं तवानया विवर्णया कृपनया मानुष्या राक्षसेश्वर नूनमस्या महाराज न दिव्यान् भोगसस्तमान् विदधात्यमरश्रेष्ठः तव बाहुबलार्जितान् अकामां कामया नस्य शरीरमुपपत्यते इच्छन्तीं कामया नस्य प्रीतिर्भवति शोभना एवमुक्तस्तु राक्षस्य समुत्क्षिप्तस्ततो बली प्रहसन्मेघसङ्कासो राक्षसः सन्न्यवर्तत प्रस्थितः स दशग्रीवः कम्पयन्निव मेदिनीं ज्वलद्वास्करवर्णाभं प्रविवेशनिवेशनं देवगन्धर्वकन्यांश्च नागकन्याश्च सर्वतः परिवार्यदशग्रीवं विविशुस्तद्गृहोत्तमं समैदिलीं धर्मपरामवस्थितां प्रवेपमानां परिभत्स्य रावणः विहाय सीतां मदनेन मोहितः स्वमेव प्रविवेशभास्वरम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे द्वाविंशत्सर्गः